अथ श्रीमन्नारायणीयं चत्वारिंशत्तमं दशकं पूतनामोक्षम्। तदनुनन्दममन्तशुभास्पदं नृपपुरीं करदानकृते गतम् समवलोक्य जगात भवत्पिता विदितकंससहाय जनोद्यमः। अयि सखे तव बालकजन्म मां सुखयतेत्य निजात्मज जन्मवत् इति भवत्पितृतां व्रजनायके समथिरोऽप्य शशंसतमादरात्। इह च सन्त्यनिमित्तशतानि ते कटकसीम्नि ततो लघुगम्यताम् इति च तद्वचसा व्रजनायकः भवतपायभिया द्रुतमाययौ। अवसरे खलु तत्र च काचन व्रजपते मथुराकृतिरङ्गना तरलषट्पदलालितकुन्तला कपटपोतकते निकटं गता। सपदि साहृत बालकचेतना निशिचरान्वयजा किल पूतना व्रजबधूष्विह केयमिति क्षणं विमृशतीषु भवन्तमुपाददे ललितभावविलासहृतात्मभिः युवतिभिः प्रतिरोद्धुमपारिता स्तनमसौ भवनान्तनिषेदुषी प्रदतुषी भवते कपटात्मने समधिरुह्य तदङ्गमशङ्कितः त्वमथ बालकलोपनरोषितः महदिवाम्रफलङ्कुचमण्डलं प्रतिचुचूषिततुर्विषदूषितम् असुभिरेव समन्थयति त्वयि स्तनमसौ स्तनितोपमनिस्वना निरपतद्भयदादिनिजौ वपुः प्रतिगता प्रविसार्य भुजावुभौ भयदघोषण भीषण विग्रह श्रवण दर्शनलो मोहितवल्लभे व्रजपते ततुरस्थलखेलनं ननुभवन्तमगृह्णत गोपिकाः भुवनमङ्गलनामभिरेव ते युवतिभिर्बहुधा कृतरक्षणः त्वमयि वातनिकेतननाथ माम् अगतयन् कुरु तावकसेवकम् इति श्रीमन्नारायणीये पूतनामोक्षन्नाम चत्वारिंशत्तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।